सर्वसर्वशिवस्थाणो भूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः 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 सर्वसर्वशिवस्थाणो भूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः
सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः
सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वसर्वशिवस्थाणुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः
सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः सर्वशिवस्तानुभूतादिर्निधिरव्ययः संभावो भावनो भर्तप्रभवा प्रभुरीश्वरः